वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरणविभागे सहायकाचार्यरूपेण नियुक्तोऽस्मि। अद्य भवतां पुरतः परिभाषेन्दुशेखरस्य प्रथमप्रकरणे व्यपदेशिवदेकस्मिन् इति परिभाषा वर्तते। तां परिभाषाम् आधारीकृत्य पाठयिष्यामि। तत्र अस्यां परिभाषायां ये मुख्याः अंशाः सन्ति ते इत्थं वर्तन्ते। तत्र आदौ व्यपदेशिवदेकस्मिन् इति परिभाषायाः अवतरणं, नाम इयं परिभाषा किमर्थम् आरब्धा, परिभाषायाः अर्थः, तत्र एकस्मिन् इति शब्दस्य किं प्रयोजनम्, अस्याः परिभाषायाः लोकन्यायसिद्धत्वम्, अस्याः परिभाषायाः अशास्त्रीय अतिदेशे किं फलम् इत्येतत् सर्वम् अद्य विस्तरेण भवतां पुरतः अस्मिन् पाठे प्रतिपादयिष्यामि। इतः प्राक्तन परिभाषायां भवद्भिः अधीतं यत् पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषायां पदम् अङ्गं च विशेष्यीकृत्य पदाधिकारे अङ्गाधिकारे च तदन्तविधिर्भवति इति निरूपितं। परन्तु पदाङ्गाधिकारे एव तयोः विशेषत्वेन तदन्तस्य तस्य च ग्रहणात् ततः अन्यत्र विशेषणविशेष्यभावेन येन विधिस्तदन्तस्य इति सूत्रबलात् केवलं तदन्तस्य कार्यं सिद्ध्येत्, न तु तस्यापि। तथा सति क्वचित् दोषो भवति। अतः व्यपदेशिवदेकस्मिन् इति परिभाषा भाष्ये पठिता। तत्र पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषा स्वीकारे पदमङ्गं च विशेष्यीकृत्य पदाधिकारे अङ्गाधिकारे च तदन्तविधिर्भवति। तथा सति पदस्य अङ्गस्य च विधीयमानं कार्यं पदस्य अङ्गस्य च भवति, तथैव तदन्तस्यापि। परन्तु पदाङ्गाधिकारे एव तयोः विशेष्यत्वेन तदन्तस्य तस्य च ग्रहणात् ततः अन्यत्र विशेषणविशेष्यभावेन येन विधिस्तदन्तस्य इति सूत्रबलात् केवलं तदन्तस्य कार्यं सिद्ध्येत्, न तु तस्यापि। एवं सति प्रातिपदिकाधिकारः यत्र वर्तते तत्र प्रातिपदिकं विशेष्यं भवति। तत्तत् सूत्रे उच्चरित आनुपूर्वी विशिष्टं प्रातिपदिकं च विशेषणं भवति। तथा सति सूत्रानुसारेण यद्यत् आनुपूर्वी विशिष्टं प्रातिपदिकं विशेषणीकृतं तत्र तस्य प्रातिपदिकस्य सूत्रेण विधीयमानं कार्यं तदानुपूर्वी विशिष्टान्तस्य भवति इति। तत्र प्रातिपदिकारे अतय इति सूत्रं पठितं वर्तते। अतः इति तस्य विशेषणं, तेन अदन्तात् प्रातिपदिकात् इत्याद्यर्थः सिद्ध्यति। यथा दाक्षिः इत्याद्युदाहरणं। दक्षस्यापत्यं पुमान् इत्यर्थे अदन्तप्रकृतिकषष्ठ्यन्तात् दक्ष इति प्रातिपदिकात् अतय्य इति सूत्रेण इय प्रत्यये कृते दक्ष इ इत्यवस्थायां यजिभम् इति सूत्रेण भत्वात् यस्येति च इत्यनेन भस्य अवर्णस्य लोपे दक्ष इ इति जाते तद्दितेष्वचामादेः इत्यनेन आदिवृद्धौ दाक्षी इति जाते पुनः प्रातिपदिकत्वात् तद्दितान्तत्वात् सौ विभक्तिकार्ये दाक्षिः इति सिद्ध्यति। तद्वत् वासुदेववाचकात् केवलाद् अकारादपि अस्यापत्यम् इत्यर्थे इः इति रूपम् इष्टं। परन्तु केवलात् अ इति प्रातिपदिकात् अदन्तत्वाभावात् अतय्य इति सूत्रेण इय न सिद्ध्यति। अतः तत्साधनाय परिभाषेयम् आरब्धा व्यपदेशिवदेकस्मिन्। अस्याः परिभाषायाः अर्थः भवति विशिष्टः अपदेशः व्यपदेशः, मुख्यः व्यवहारः इत्यर्थः। व्यपदेशः अस्य अस्ति इति व्यपदेशी, व्यपदेशिनि इव व्यपदेशिवत्, तत्र तस्यैव इति सप्तम्यन्तात् वति प्रत्ययः। यद्वा व्यपदेशिना तुल्यं वर्तते इति व्यपदेशिवत् तेन तुल्यं क्रिया चेद्वतिः इति सूत्रेण वति प्रत्ययः। एकस्मिन् नाम असहाये अपि मुख्यव्यवहारवत् कार्याणि कर्तव्यानि इति सामान्यः अर्थः सिद्ध्यति। तत्र ग्रन्थकारः परिभाषायां निमित्तसद्भावादिति पदमध्याहृत्य अर्थम् एवं वर्णयति। निमित्तसद्भावात् विशिष्टः अपदेशः व्यपदेशः अस्य अस्ति इति व्यपदेशी। यस्तु निमित्तहेत्वभावात् असहायः तस्मिन्
व्यपदेशिना तुल्यं कार्यं कर्तव्यम् इति। तथा च निमित्तसद्भावाद् इत्यस्य अर्थः मुख्यव्यवहारहेतु इति। निमित्तमित्युक्ते कस्य इत्याकाङ्क्षायां प्रकृतपरिभाषया मुख्यव्यवहारस्यैव अतिदिश्यमानपदार्थत्वात् प्रत्यासत्या तस्यैव निमित्तमत्र विवक्षितः। एवम् अध्याहृते निमित्तसद्भावात् इति पदे सम्पूर्णार्थः एवं सम्पद्यते। निमित्तसद्भावात् अदन्तत्वादि मुख्यव्यवहारस्य निमित्तम् आकारात् पूर्वं यत् वर्णान्तरसमभिव्याहाररूपं ससहायत्वम् इति तत्सद्भावात् विशिष्टः अपदेशः अदन्तत्वादि मुख्यः व्यवहारः यस्य दक्ष इत्यादिकस्य अस्ति सः व्यपदेशी। यस्तु अकारमात्रं व्यपदेशहेत्वभावात् अदन्तत्वरूप मुख्यव्यवहारस्य यः हेतुः वर्णसमभिव्याहाररूपहेतुः तदभावात् अविद्यमानव्यपदेशः असहायः केवलः अकारः सः तेन तुल्यं दक्ष इति अदन्तेन तुल्यं भवति। एवञ्च परिभाषया केवले अकारेपि यथा दक्षशब्दे अदन्तत्वरूपमुख्यव्यवहारः वर्तते तद्वत् अदन्तत्वरूपमुख्यव्यवहारम् अतिदिश्य अतञ् इत्यनेन विधीयमानः इञ् सिद्ध्यति। तेन वासुदेववाचकात् केवलात् असहायादपि अकारात् अदन्तत्वम् अतिदिश्य अस्यापत्यम् इह इति अभिष्टं रूपं साध्यते। तत्र अतः तस्मिन् एकस्मिन् असहायेपि अकारे मुख्यव्यवहारः कर्तव्यः। तेन प्रकृते अदन्तप्रातिपदिकप्रकृतिकात् षष्ट्यन्तात् दक्षशब्दात् यथा अतञ् इत्यनेन इञ सिद्ध्यति तद्वत् वासुदेववाचकात् केवलात् असहायादकारादपि अदन्तत्वव्यवहारातिदेशात् इञ सिद्ध्यति। तेन अस्यापत्यम् इह इति अभिष्टं रूपं सिद्ध्यति। अथ इदानीं परिभाषया अतिदिश्यमानौ आदित्व अन्तत्वधर्मौ केन सम्बन्धेन विशिष्टौ विवक्षितौ इति विचार्यते। तत्र आद्यन्तवदेकस्मिन् इति सूत्रे भाष्ये सत्यन्यस्मिन् यस्मात् पूर्वं नास्ति परमस्ति सः आदिः इत्युच्यते। सत्यन्यस्मिन् यस्मात् परं नास्ति पूर्वमस्ति सः अन्तः इत्युच्यते इत्याद्यन्तशब्दौ निरुक्तौ। अनेन स्पष्टं यत् आदिः अन्तो वा कस्मिंश्चित् समुदाये एव भवितुम् अर्हतः। तादृश आद्ये अन्त्ये च विद्यमानः धर्मः आदित्वम् अन्तत्वं च तत्समुदाय विशिष्टं भवति। तदेव किञ्चित् परिष्कृत्य एवं वक्तुं शक्यते। स्वघटकत्व स्वघटकपूर्वत्व स्वघटक उत्तरत्व अभाववत्व एतत् त्रितय संबंधेन यत्किंचित् समुदाय विशिष्टे आदिशब्दः शक्तः। एवमेव स्वघटकत्व स्वघटक उत्तरत्व स्वघटक पूर्वत्वाभाववत्व एतत् त्रितय संबंधेन यत्किंचित् समुदाय विशिष्टे अन्तः शब्दः शक्तः। स्वशब्देन अत्र समुदायः विवक्षितः। परिष्कृतस्य दक्षशब्दे समन्वयं पश्यामः। स्वं नाम दकार अकार ककार शकार अकार इति समुदायः। तत्समुदाय घटकीभूताः सर्वे वर्णाः। तद्घटकत्वरूपधर्मः तत्तद्वर्णेषु तद्घटकत्वधर्मवान् अकारः तद्घटकत्वधर्मवत्वम् अकारे इति प्रथमसम्बन्धः। स्वं नाम समुदायः तत्समुदाय घटकीभूतेभ्यः पूर्वपूर्ववर्णेभ्यः उत्तरः यः वर्णः तादृश उत्तरत्वधर्मः उत्तरवर्णे तादृश उत्तरत्वधर्मवान् अकारः तादृश उत्तरत्वधर्मवत्वम् अकारे इति द्वितीयः सम्बन्धः। एवमेव स्वं नाम समुदायः तत्समुदाय घटकीभूत उत्तरत्वधर्म विशिष्टे वर्णे अकारे तदवधिकपूर्वत्वस्य तत्समुदाय घटकीभूत वर्णान्तरेषु सत्वात् स्वस्मिन् तादृशपूर्वत्वाभाव रूपधर्मस्य अभावात् स्वघटकपूर्वत्वाभावः अकारे इति तृतीयसम्बन्धः। अनया रीत्या एतत् त्रितयसम्बन्ध विशिष्टः समुदायः दक्ष इति। तत्र अदन्तत्वरूपः व्यवहारः मुख्यः भवति इति आयातम्। एवमेव यथा आदित्व अन्तत्व धर्मौ
संबंधत्रयेण विशिष्टौ तद्वत् परिभाषायाम् एकस्मिन् शब्दवृत्तिः असहायत्वरूपधर्मोऽपि संबंधत्रयेण विशिष्टः भवति इति अधुना उच्यते। तत् कथम् इत्युक्ते परिभाषायाम् एकस्मिन् शब्दवृत्ति असहायत्वधर्मोऽपि मुख्यधर्माश्रय असमभिव्याहृतत्व मुख्यधर्माश्रय अघटितत्व मुख्यधर्माश्रय अघटकत्व एतत् त्रितय संबंध विशिष्टः भवेदिति बोध्यम्। एतस्य वासुदेववाचके केवले अकारे समन्वयं पश्यामः। अत्र मुख्यः धर्मः इत्युक्ते अदन्तत्वधर्मः, तदाश्रयः यत्किञ्चित् समुदायः, यतः समुदाये एव आदित्व अन्तत्वस्य संभवात्। तत्र समुदाये असमभिव्याहृतः अयम् अकारः। असमभिव्याहृतो नाम केनापि सह न उच्चारितः। तद् असमभिव्याहृतत्वम् अकारे इति प्रथमसम्बन्धः। मुख्यः धर्मः अदन्तत्वधर्मः, तदाश्रयः यत्किञ्चित् समुदायः, तेन अघटितः अकारः, तत् अघटितत्वम् अकारे इति द्वितीयसम्बन्धोऽपि आयातः। एवमेव मुख्यः धर्मः अदन्तत्वधर्मः, तदाश्रयः यत्किञ्चित् समुदायः, तस्य अघटकः अकारः, तद् अघटकत्वम् अकारे इति तृतीयसम्बन्धोऽपि सम्पन्नः। एतत् त्रितयसम्बन्धेन विशिष्टः भवति असहायत्वधर्मः। अधुना परिभाषायाम् एकस्मिन् इत्यस्य प्रयोजनं किम् इति विचारयामः। अत्र परिभाषायां यदि एकस्मिन् इति पदं न स्यात् तर्हि ससहायेऽपि कस्मिंश्चित् वर्णमात्रे मुख्यव्यवहारातिदेशात् क्वचित् दोषाः आपद्येरन्। तत्र प्रथमः दोषः सभासन्नयने भव इत्यर्थे भकारोत्तरवर्तिनि ससहायेऽपि आकारे आदित्वमारोप्य ततः वृद्धसंज्ञायां वृद्धाच्छ इति छप्रत्ययापत्तिः। वृद्धिर्यस्य चामादिस्तद्वृद्धम् इति वृद्धसंज्ञाविधायकशास्त्रेण यस्य समुदायस्य अचां मध्ये आदिः अच् वृद्धिसंज्ञकः तस्यैव वृद्धसंज्ञा विधीयते। प्रकृते भकारोत्तरवर्तिनि आकारे स्वघटकत्व स्वघटकपूर्वत्वस्य सत्वेन वर्णान्तरप्रयुक्त उत्तरत्वस्य आकारे सत्वात् स्वघटक उत्तरत्वाभाववत्वस्य अभावेपि प्रकृतपरिभाषया स्वघटक उत्तरत्वाभाववत्वरूपविशेषणस्य आरोपेण पूर्वोक्तत्रितयसम्बन्धेन समुदायनिरूपित आदित्वस्य अतिदेशात् सभासन्नयन शब्दस्य वृद्धत्वात् तस्मात् छप्रत्ययापत्तिः। एवमेव द्वितीयदोषः भवति असहाये एकस्मिन् इति यदि पदं नास्ति इति चेत् दरिद्राधातौ रेफोत्तरवर्तिनि ससहायेऽपि इकारे अन्तत्वमारोप्य ईवर्णान्तधातोः ऐरच्चित्तेन विधीयमानः अच् प्रत्ययः स्यात्। तत् कथम् इत्युक्ते रेफोत्तरवर्तिनि इकारे स्वघटकत्व स्वघटक उत्तरत्वस्य सत्वेन वर्णान्तरप्रयुक्त पूर्वत्वस्य ईकारे सत्वात् स्वघटकपूर्वत्वाभाववत्वस्य अभावेऽपि प्रकृतपरिभाषया स्वघटकपूर्वत्वाभावत्व रूपविशेषणस्य आरोपेण पूर्वोक्त त्रितयसम्बन्धेन समुदायनिरूपित अन्तत्वस्य अतिदेशात् दरिद्राधातोः ईकारान्तलक्षणः अच् प्रत्ययः स्यात्। अनया रीत्या यदि परिभाषायाम् एकस्मिन् इति पदं नास्ति चेत् दोषद्वयम् आपतति। तत्र प्रथमदोषवारणम् अनया रीत्या क्रियते। परिभाषायाम् एकस्मिन् इति विशेषणाभावे पूर्वोक्तदोषः प्रसज्यते इत्युक्तम्। यदा तु एकस्मिन् इति विशेषणं परिभाषायां दीयते तदा असहाये एव परिभाषा प्रवृत्तौ सभासन्नयन शब्दस्य आकारे समुदाय समभिव्याहृतत्व समुदाय घटितत्व समुदाय घटकत्वरूपधर्मस्य सत्वात् तस्य असहायत्वाभावात् स्वघटकत्व स्वघटक पूर्वत्वस्य च सत्वेपि वर्णान्तर प्रयुक्तोत्तरत्वस्य आकारे सत्वात् स्वघटक उत्तरत्व अभावत्वस्य अभावे तत्र स्वघटकत्वादि संबंधत्रय विशिष्ट समुदाय निरूपित आदित्वस्य अभावात् वृद्धसंज्ञायाः अप्रवृत्तौ न च प्रत्ययापत्तिः। एवमेव एकस्मिन् इति विशेषणे दत्ते द्वितीयदोषोऽपि वार्यते। यथा दरिद्राधातौ विद्यमाने इकारे समुदाय समभिव्याहृतत्व
समुदाय घटितत्व समुदाय घटकत्व रूप धर्मस्य सत्वात् तस्य असहायत्वाभावात् स्वघटकत्व स्वघटकोत्तरत्वस्य सत्वेपि वर्णांतर प्रयुक्त पूर्वत्वस्य ईकारे सत्वात् स्वघटकपूर्वत्वाभाववत्वस्य अभावे स्वघटकत्वादि संबंधत्रय विशिष्ट समुदाय निरूपित अंतत्वस्य अभावात् ईरचित्यनेन न ईवर्णांत लक्षणस्य अचः प्रसक्ति। उक्तरीत्या असहायेव व्यपदेशिवद्भाव स्वीकारात् हरिषु इत्यादौ सुप् समुदायः यस्मात् विहितः। उक्तरीत्या असहायेव व्यपदेशिवद्भाव स्वीकारात् हरिषु इत्यादौ सुप् यस्माद् विहितः तदादि तदन्तत्वरूप धर्म विशिष्ट समुदायस्य सत्वेन सौ समुदाय समभिव्याहृतत्व समुदाय घटितत्व समुदाय घटकत्व रूप धर्मस्य सत्वात् तस्य असहायत्वाभावात् तस्मिन् तदादित्व धर्मस्य अतिदेष्टुम् अशक्यतया सोः पदत्वं न भवति। सोः पदत्वे तु सात्पदाद्योः इति षत्वनिषेधः स्यादिति अनिष्टप्रसङ्गः। अनया रीत्या एकस्मिन् इति पदस्य किं प्रयोजनं, तदभावे कुत्र दोषः, तत्सत्वे तेषां दोषाणां परिमार्जनम् इति सम्पन्नम्। अधुना अस्याः परिभाषायाः लोकन्यायसिद्धत्वम् असहायविषयकत्वं च वर्तते इति निरूप्यते। अनया परिभाषया असहायेव व्यपदेशिवद्भावो भवति इत्येतत् लोकन्यायसिद्धम्। यथा लोकेपि बहुपुत्रसत्त्वे नैकस्मिन् ज्येष्ठत्वकनिष्ठत्वादि व्यवहारः अयं मे ज्येष्ठः कनिष्ठः मध्यमः इति, किन्तु एकपुत्रे सत्त्वैव। अस्य अयमभिप्रायः यत् लोके कस्यचित् पुरुषस्य यदि बहवः पुत्राः सन्ति तर्हि तत्र एकस्मिन् पुत्रे ज्येष्ठत्वकनिष्ठत्वादि व्यवहारः नैव क्रियते, परन्तु यस्य तु एक एव पुत्रः तत्र एकस्मिन्नेव पुत्रे अयमेव ज्येष्ठः अयमेव कनिष्ठः अयमेव मध्यमः इति व्यवहारः लोके दृश्यते। एवञ्च प्रकृतदृष्टान्तेन अस्याः असहायविषयकत्वं स्पष्टं। तेन इहापि शास्त्रे एकस्मिन् असहाये एव तदादि तदन्तत्वादिरूप मुख्यव्यवहारः विशिष्टः उपदेशः कर्तव्यः, न तु बहुषु सत्सु तेषु कस्मिंश्चित् एकस्मिन् इति। अधुना परिभाषा इयम् असहायविषये एव प्रवर्तते, अस्याः असहायविषयकत्वमेव इति यन्निरूपितं, तेन अनया परिभाषया अशास्त्रीयस्यापि धर्मस्य अतिदेशः क्रियते, तन्निरूप्यते। यथा पूर्वं निरूपितम् अस्माभिः यदि इयं परिभाषा लोकन्यायसिद्धा, अतः न अनया केवलं शास्त्रीयस्यैव धर्मस्य अतिदेशः अपि तु अशास्त्रीयस्यापि। शास्त्रीयन्नाम शास्त्रबोधितत्वं। यथा यस्मिन् विधिस्तदादाव अल्ग्रहणे येन विधिस्तदन्तस्य इत्यादिभिः शास्त्रैः बोधिताः आदित्व अन्तत्वादि धर्माः। एतद्विपरीतं शास्त्र अबोधितत्वम् अशास्त्रीयम्। यथा एकाच्त्वाद्विधर्माः ये केनापि शास्त्रेण न बोधिताः तेषामपि अतिदेशः अनया परिभाषया क्रियते। तत्क्रमेण पश्यामः। तत्र आद्यं भवति इयाय इत्यत्र एकाच्त्वनिबन्धन द्वित्वसिद्धिः। इण्गतौ इत्यस्माद् धातौ परोक्षे लिट् इति सूत्रेण लिटि प्रथमपुरुष एकवचन विवक्षायां तिपि परस्मैपदानां नलतुस् इत्यादि सूत्रेण नलादेशे अनुबन्धलोपे इ अ इति जाते लिटि धातोरनभ्यासस्य इति सूत्रेण द्वित्वे कृते इ अ इत्यवस्थायां पूर्वोभ्यास इति सूत्रेण पूर्वस्य इकारस्य अभ्यास संज्ञायां अचोण्णिति इति सूत्रेण वृद्धौ इ ऐ अ इति जाते एचो यावायावः इति सूत्रेण अयादेशे इ आय अ इति जाते ईवर्ण उवर्णान्तस्य अभ्यासस्य असवर्णे अचि इयं उवं विधायकेन अभ्यासस्य सवर्णे इति सूत्रेण अभ्यासस्य इवर्णस्य इयङ्गादेशः भवति। तस्मात् तेन सूत्रेण अत्र
इकारस्य इयङ्गादेशे इयाय इति रूपं सिद्ध्यति। परन्तु अत्र शङ्का जायते यत् इ अ इत्यवस्थायां यदा द्वित्वमिष्टं तदा अत्र इकाररूपस्य अचः एकस्यैव सत्वात् एकाचो द्वे प्रथमस्य इति द्वित्वप्रकरणे अधिकारसूत्रे एकाचिति बहुव्रीहेः आश्रयणात् नायम् इकाररूपः अच् कस्यापि अल् समुदायस्य अवयवः। तथा सति कथमत्र द्वित्वं भवति इत्याशङ्कायां परिभाषया अनया असहाये इकारे यत्किञ्चित् समुदाय निरूपित एकाच्त्वरूप अशास्त्रीयस्य धर्मस्यापि अतिदेशात् द्वित्वसिद्धिः। द्वितीयं भवति इति रूपे भू इत्यस्य अंगत्वसिद्धि। भू सत्तायाम् इत्यस्मात् धातोः वर्तमाने लट् इति लटि प्रथमपुरुषे एकवचन विवक्षायां तिपि तिपः तिंशित् सार्वधातुकम् इत्यनेन सार्वधातुकसंज्ञायां कर्तरि शप् इत्यनेन शपि शपः शित्वात् पुनः सार्वधातुकसंज्ञायां भू अति इत्यवस्थायां इगन्तस्य अंगस्य गुणः स्यात् सार्वधातुकार्धधातुकयोः परयोः इत्यर्थकेन सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण भकारोत्तरवर्तिनः ऊकारस्य गुणे ओकारे तस्य एचो यावायावः इति अवादेशे भवति इति रूपं सिद्ध्यति। तत्र शङ्का भवति यत् भू अ ति इत्यवस्थायाम् इगन्ताङ्गस्य गुणे कर्तव्ये यस्मात् प्रत्यये विधिस्तदादि प्रत्ययेङ्गम् इत्यनेन विधीयमाना अंगसंज्ञा यस्मात् प्रत्ययो विहितः तदादि शब्दस्वरूपं तत्प्रत्यये परे अंगं भवति इत्यर्थकरणात् भू अ इति विकरणविशिष्टस्य न तु भूमात्रस्य। परन्तु भू अ इति विकरणविशिष्टः न इगन्तः। यस्तु इगन्तः भू इति न तदङ्गं तर्हि अत्र कथं वा सार्वधातुकगुणः स्यात्। अतः प्रकृतपरिभाषया भूमात्रे प्रत्ययपरकत्वाभावेपि अशास्त्रीय अतिदेशात् अंगत्वं प्रसाद्य गुणो विधीयते। परिभाषया अशास्त्रीय अतिदेशस्य फलानि उच्यमानानि सन्ति। तत्र तृतीयं फलं भवति इयान् इत्यादौ तद्धितान्तत्व निबन्धन प्रातिपदिकत्व सिद्धि। तथा ही इदं शब्दात् इदं परिमाणम् अस्य इत्यर्थे किमिदं भ्यां वोघः इति सूत्रेण वतु प्रत्यये अनेनैव सूत्रेण वस्य घादेशे इदं घत् इति दशायाम् आयनेयी नीयः फटकजगां प्रत्ययादीनाम् इत्यनेन घस्य इयादेशे इदम् इयत् इति जाते इदं किमोरीष्की इत्यनेन सूत्रेण इदं शब्दस्य ईशादेशे शित्वात् सर्वादेशोऽयं भवति। तस्मात् सम्पूर्णस्य इदं शब्दस्य ईशादेशे अनुबन्धलोपे इयत् इति जाते यचिभम् इत्यनेन भत्वे यस्येति च इत्यनेन ईकारलोपे इयत् इत्यस्य तद्धितान्तत्वात् प्रातिपदिकत्वे सौ उगितचां सर्वनाम स्थाने अधातोः इत्यनेन नुमागमे इयन् त स इत्यवस्थायां सर्वनाम स्थाने चा संबुद्धौ इत्यनेन उपदा दीर्घे इयान् त स इति जाते सकारस्य हलन्यादिलोपे तकारस्य च संयोगान्तलोपे इयान् इति रूपं सिद्ध्यति। अत्र प्रश्नः भवति यत् इयत् इति प्रत्ययमात्रं वर्तते तस्य तद्धितान्तत्वाभावात् कार्यकालपक्षे प्रातिपदिकसंज्ञा न स्यात्। प्रकृते प्रकृत्यंशस्य पूर्णतः लोपे प्रत्ययमात्रांशस्य तदन्तत्वाभावात्। अतः प्रकृतपरिभाषया कार्यकालपक्षे तद्धितान्त तदादित्वरूपस्य अशास्त्रीयस्य अतिदेशात् अत्र प्रातिपदिकत्वसिद्धिः भवति। तेन इयान् इति रूपं सिद्ध्यति। अनया रीत्या अशास्त्रीय अतिदेशस्य कुत्र कुत्र फलं भवति इति निरूपितं। सम्प्रति इयाय इत्यादि स्थलेषु कैयटस्य मतं नागेशात् भिन्नं वर्तते। तत्र इयाय इत्यादि स्थले कैयटस्य मतं किमिति निरूपयामः। कैयटः एवम् अभिप्रैति यत् यो अर्थवान् तत्र अर्थस्य त्यागोपादानाभ्याम् एकाच् व्यपदेशः यथा इयाय इत्यादौ अर्थवतः धातोः अयं वर्णरूपः एकः अच् इति
अस्य कैयटोक्तस्य अयमभिप्रायः भवति यत् धातोः फलं व्यापारश्च अर्थद्वयम्। तादृश शब्दार्थ उभयवृत्तिरूप धातुना शब्दार्थयोः समुदायः उच्यते। तेन तादृशस्य समुदायस्य अयमेकः वर्णः अवयवः। तत्र द्वित्वे कर्तव्ये एकाचो द्वे प्रथमस्य इति सूत्रे एकः अच् यस्य इति अन्यपदार्थस्य विवक्षा भवति। तदा अन्यपदार्थः शब्दार्थोभयवृत्ति समुदायरूपधातुः भवति इति अन्यपदार्थविवक्षायाम् अर्थस्य उपादानं क्रियते। अनेन ईशब्दस्य तस्यार्थस्य च एकः समुदायः सम्पन्नः। एतादृशकल्पितसमुदायस्य अवयवस्य द्वित्वं कान्तातरणन्यायेन अर्थं परित्यज्य केवलस्य शब्दमात्रस्य इकारमात्रस्य क्रियते। तत्र कान्तातरणन्यायस्य अयमर्थः भवति, यदा कश्चित् वनं पारं गन्तुमिच्छति तदा तं पारं गमयितुं केचन तेन सह गच्छन्ति। तस्य पारगमनानन्तरं तं परित्यज्य ते प्रत्यायान्ति। अत्रापि द्वित्वे कर्तव्ये अन्यपदार्थविवक्षायाम् अर्थस्य उपादानं कृत्वा द्वित्ववेलायाम् एकाज्मात्रस्य द्वित्वम् इति कृत्वा अर्थस्य त्यागः क्रियते। एतादृशरीत्या इयाय इत्यादौ एकाच्त्वव्यपदेशात् व्यपदेशिवद्भावः साध्यः इति कैयटस्य मतम्। तत्र इयाय इत्यादि स्थले कैयटेन अर्थस्य त्यागोपादानाभ्याम् एकाज्व्यपदेश इति यदुक्तं तद्भाष्यविरुद्धम् इति कृत्वा ग्रन्थकारः नागेशः तन्मतं निरस्यति। तथा हि उपर्युक्तरीत्या कैयटेन यन्मतं प्रदर्शितं तस्य भाष्यविरुद्धत्वात् तन्न स्वीकार्यं। कुतः इति चेत् कैयटेन अर्थस्य त्यागोपादानाभ्याम् इत्यादि मार्गेण व्यपदेशिवद्भावः साधितः तत्र। परन्तु अनया रीत्या उच्यमाने स मुख्यव्यवहारः एव भवति, न तु तत्र व्यपदेशिवद्भावः। यतः भाष्येपि एकपदारिक् इत्यादि स्थले भाष्यकारेण अर्थस्य त्यागोपादानाभ्यां मुख्यव्यवहारः एव स्वीकृतः, न तु तत्र व्यपदेशिवद्भावः भाष्यकारैः उक्तः। यजुर्वेदे यत् तत् इत्याद्यः ऋचः सन्ति तासां वाचकः भवति एकपदा इति शब्दः। अत्र संशयः जायते यत् एकपदा इति व्यवहारः अत्र कथं संगच्छते, यतः इदम् एकं पदं स्वतः वर्तते। अत्र एकं पदं यस्यां रुचि इति बहुव्रीहौ एकपदा इति शब्दः निष्पाद्यते। परन्तु अत्र कः अन्यपदार्थः यस्मिन् इदम् एकपदं वर्तते इत्याशङ्कायां भाष्यकारेण उक्तं यदत्र एकं पदं स्वस्मिन्नेव, अतः नात्र व्यपदेशिवद्भावः अपेक्षितः। कथनस्य अयमभिप्रायः वर्तते यत् रिक्त्वं नाम शब्दार्थोभयवृत्तिरूपधर्मः। अतः शब्दार्थोभयरूप समुदायस्य शब्दमात्रम् एकं पदं, तस्मात् तादृशसमुदायस्य इदमेकं पदमिति मुख्यव्यवहारः एव अयम् इति समाहितं भाष्ये। यदि एकपदा इत्यत्र भाष्यकारेण शब्दार्थोभयवृत्तिरूपधर्ममादाय मुख्यव्यवहारं स्वीकृत्य व्यपदेशिवद्भावः नाङ्गीकृतः तत्र एकपदारिक् इत्यत्र, तर्हि तुल्यया रीत्या इयाय इत्यादौ एकाच्स्वरूपधर्मस्यापि धातोः शब्दार्थ उभयवृत्तित्वात् तत्रापि मुख्यव्यवहारेणैव कार्यसिद्धौ इयाय इत्यादौ कण्ठतः व्यपदेशिवद्भावस्वीकारः भाष्यकारस्य असङ्गतमेव स्यात्। परन्तु कैयटेन तथा न उक्तं। कैयटेन अर्थस्य त्यागोपादानाभ्याम् इत्यादि स्वीकृत्य तत्र व्यपदेशिवद्भावः स तु अयुक्तः एव। तस्मात् भाष्यविरुद्धत्वात् कैयटमतं न युक्तम्। सम्प्रति एकाच्त्वादिव्यवहारोऽपि लोकन्यायसिद्धः एव इति निरूप्यते। भाष्यकारेण एकाच्त्वादिव्यवहाराय व्यपदेशिवद्भावः स्वीकृतः, तदपि लोकन्यायसिद्धम् इति कथमिति चेत् यथा लोके एकपुत्रे एव तत्तद् ज्येष्ठत्वादिधर्मारोपेण ज्येष्ठत्वकनिष्ठत्वादिव्यवहारः अथवा शिलापुत्रकस्य शरीरम् इत्यादौ अचेतनायां शिलायां यद्यपि प्राणिनिष्ठबाल्याद्यवस्थायाः सम्बन्धः नास्ति, तथापि तत्र बाल्याद्यवस्था विशिष्टशरीर
समुदायत्वारोपेण शिलापुत्रकस्य इदं शरीरम् इत्याद्यवयवावयवी भावसम्बन्धरूपव्यवहारः क्रियते तद्वत् इयाय इत्यादौ एकात्वस्थलेपि अच्समुदायत्वरूप धर्मारोपेण एकः अच् अस्य इत्यादि व्यवहारः संगच्छते। असहायेव अस्याः प्रवृत्तौ भवति इत्यत्र दोषापादनं क्रियते सम्प्रति। अधुना अत्र शंका जायते यत् असहाये एव एतस्याः प्रवृत्तिर्भवति इति पूर्वं निरूपितं। तद्रीत्या भवति इत्यादौ भू अति इत्यवस्थायां भू इत्यस्य अंगसंज्ञा न स्यात्, यतः भू इति तत्र न असहायः अपितु ससहायः। यस्मात् प्रत्ययविधिस्तदादि प्रत्ययंगमिति सूत्रेण प्रत्ययपरे तदादि शब्दस्वरूपस्यैव अंगत्वविधानात् प्रकृते शपासः उच्चरितत्वात् भू अ इति समुदायस्य तत्र सत्वाच्च तथा सति भू इत्यस्य अंगत्वाभावे भवति इति रूपं न स्यात् इति दोषः। अस्य दोषस्य वारणं लोकन्यायेनैव भवति। तत्र लोकन्यायेन ससहायत्वं सजातीयमेव इति स्वीकृत्य दोषवारणं क्रियते। कथमिति पश्यामः। भू इत्यस्य ससहायत्वम् आपाद्य अंगसंज्ञा अप्रसक्तिरूपदोषं परिहर्तुं लोकन्यायेन एवं समादधाति तत्र ग्रन्थकारः ससहायत्वं च अत्र परिभाषायां सजातीयमेव स्वीक्रियते न तु विजातीयमपि। यथा लोके विजातीयकन्यादिसत्त्वेपि एकस्मिन् पुत्रे ज्येष्ठत्वादिव्यवहारः दृश्यते तद्वत् प्रकृतेऽपि तिं निरूपित अंगत्वे कार्ये भू इत्यस्य ससहायत्वेऽपि शब्द निरूपित अंगत्वे कर्तव्ये भू इत्यस्य न ससहायत्वम्। यतः शब्द निरूपित अंगसंज्ञायां क्रियमाणायां भू न केनापि सजातीयेन ससहायः। तस्मात् तस्य असहायत्वं लोकन्यायेन साधयित्वा भवति इत्यत्र यः दोषः आपादितः पूर्वपक्षिणा स परिहृतः। अधुना निजौ चत्वार एकाचिति भाष्यकारेण उक्तम् एकाचो द्वे प्रथमस्य इति। तत्र असहाये एव एतत् परिभाषा प्रवृत्तौ निजौ चत्वार एकाच् इति भाष्यस्य असंगतिः स्यात्। असहाये एव एतत् परिभाषा प्रवृत्तौ एकाचो द्वे प्रथमस्य इति सूत्रभाष्यस्थं निजौ चत्वारः एकाच् इति वचनमेव असंगतं स्यात्। यतः निज धातौ त्रयः एव अचः संभवन्ति निज इज नि इति। ई मात्रे एकाच् व्यवहारः व्यपदेशिवद्भावं विना न संभवति। परन्तु इकारस्य तत्र वर्णान्तरैः समभिव्याहृतत्वात् ससहायत्वे एकाच् व्यपदेशः कर्तुं न शक्यते। तथा सति भाष्यकारेण कथं निजौ चत्वार एकाच इत्युक्तम् असहाये एव एतत् प्रवृत्तौ तद्भाष्यस्य असंगतिः स्यात् इति दोषः आपाद्यते पूर्वपक्षिणा। वस्तुतः तद्भाष्यम् एकदेशी भाष्यम्। तस्मात् निजौ चत्वार एकाच् इति भाष्यस्य अपर्यालोचनया प्रवर्तितत्वात् तद्भाष्यम् एकदेशी इति ग्रन्थकार आशयः। अतः न कुत्रापि विरोधः। तस्मात् त्रयाणामेव आपत्तौ एव तद्भाष्य तात्पर्यम् इति सिद्धान्तः। अधुना प्रसंगात् तास्यनुदात्तेत इति सूत्रे भाष्ये अर्थवता व्यपदेशिवद्भावः इति वचनं पठितं भाष्यकारेण तन्निरूप्यते। तत्र कैयटेन अर्थवता इति प्रतीकमादाय यः शब्दः अर्थवान् सः अर्थस्य त्यागोपादानाभ्यां भेदं प्रतिपद्यते। यथा इयाय इत्यत्र इण् धातुः ततः एकाजिति व्यपदिश्यते इत्युक्तम्। एतन्मूलकतयैव इयाय इत्यादौ एकाच्त्वनिबन्धन द्वित्वसिद्धिः इत्यादि रीत्या अन्यथैव तेन कैयटेन व्याख्यातम्। परन्तु भाष्यकृतः नात्र तात्पर्यं तस्य वचनस्य। अर्थवता व्यपदेशिवद्भावः इत्यस्मिन् वचने अर्थवत्पदेन असहायत्वमेव उपलक्षितम्। अर्थबोधकेन शब्देन व्यपदेशि सदृशः भावः कार्यं लभते इति तद्वाक्यस्य अर्थः।
प्रायः असहाय एव अर्थवत्वम् इत्यस्य फलं भवति कुरुते इत्यादौ तप्रत्ययस्थ अकारः अचां मध्ये अन्त्यः सः आदिः यस्य इति व्यवहारे असहाय एव तत्र तस्य अनर्थकत्वेपि असहायत्वात् अचोन्त्यादिटिः इति टिसंज्ञा सिद्ध्यति। अत एव प्रायः अर्थवत्वम् इति स्वीकृतं। तत्र प्रायः पदस्य इदं फलं भवति। अनया रीत्या अस्याः परिभाषायाः विषयः समाप्तः। अधुना संगृह्य अद्य अस्मिन् पाठे अस्माभिः किं किं विचारितं तत् पुनः एकवारं कथयामि। तत्र पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषा स्वीकारे पदाङ्गाधिकारे एव तयोः विशेष्यत्वेन तदन्तस्य तस्य च ग्रहणात् ततः अन्यत्र विशेषणविशेष्यभावेन येन विधिस्तदन्तस्य इति केवलं तदन्तस्य कार्यं सिद्ध्येत् न तु तस्यापि। तस्मात् केवलात् वासुदेववाचकात् अकारात् अदन्तत्वाभावात् अतय इति न सिद्ध्यति। एतादृशदोषः आपद्यते। तस्मात् तादृशदोषवारणाय व्यपदेशिवदेकस्मिन् इति परिभाषा आरब्धा। परिभाषायाः अर्थः निमित्तसद्भावादेकस्मिन् असहाये मुख्यव्यवहार इति आरोपात् व्यपदेशिनीव कार्याणि सिद्ध्यन्ति इति। एकस्मिन् इति विशेषणात् सभासन्नयने भव इत्यत्र आकारस्य ससहायत्वात् वृद्ध्यसंज्ञा प्रयोज्यः वृद्धाच्छ इति च प्रत्ययो न भवति। एवमेव दरिद्रा धातोः ईवर्णान्तलक्षणः अच् न भवति। यथा लोके बहुपुत्रसत्त्वे नैकस्मिन् ज्येष्ठत्वादि व्यवहारः किन्तु एकपुत्रसत्त्वे एव तद्वत् शास्त्रेपि एकस्मिन् व्यपदेशिनी इव कार्याणि सिद्ध्यन्ति। अनया रीत्या लोकन्यायसिद्धत्वादेव अशास्त्रीयस्यापि अतिदेशः अनया क्रियते। तेन इयाय इत्यत्र एकाच्त्वनिबन्धनद्वित्वसिद्धिः भवति। भवति इत्यादौ भूमात्रस्य तदादित्वमादाय अंगत्वम् इत्यादीनि कार्याणि सिद्ध्यन्ति। इयाय इत्यादौ अर्थवतः धातोः अर्थस्य त्यागोपादानाभ्याम् एकाद्व्यपदेशः इति कैयटेन यदुक्तं तद् एकपदारिक् इत्यत्र भाष्यविरोधात् अर्थस्य त्यागादिना मुख्यव्यवहारस्यैव भाष्यकृता तत्र स्वीकृतत्वात् न युक्तम्। परिभाषायां ससहायत्वं च सजातीयमेव तद्भिन्नम् असहायत्वम् इति स्वीकारादेव भवति इत्यत्र भूमात्रस्य शपः विजातीयत्वेन असहायत्वा तत्र अंगत्वसिद्धिः। निजौ चत्वारः एकाच इति भाष्यस्य एकदेशयुक्तित्वात् ससहाये न व्यपदेशिवद्भावः इति अर्थवता व्यपदेशिवद्भावः इति वचनस्यापि प्रायिकत्वं तेन असहाये एव अर्थवत्वं तत्रैव व्यपदेशिवद्भावः इत्यादि विषयाः विस्तरेण अस्माभिः अस्मिन् पाठे विचारिताः। अनया रीत्या अयं पाठः समाप्तः। शुभं भूयात्।